नमस्काराः सुहृदाः। सिद्धांत कौमुद्याः भवादि प्रकरण पाठे भवतां समेषां श्रोतॄणां स्वागतम् अस्ति। विगते पाठे रेश्री हेश्री ह्रेश्री अव्यक्ते शब्दे इत्येतत् पर्यन्तं धातूनां रूपाणि निगदितानि। ततः अग्रे काश्री शब्दकुत्सायाम् इत्यारभ्य अग्रे केषाञ्चित् धातूनां रूपाणि निगदितुं प्रयत्यन्ते। तत्र इदं वक्तव्यं यद् अद्य आरभ्य अयं पाठः फेसबुक मध्ये लाइव सजीव रूपेण प्रसार्यते। किंच अयं पाठः आगामिनि दिवसे व्हाट्सएप मध्ये यूट्यूब मध्ये अपि प्राप्तुं द्रष्टुं श्रोतुं वा शक्येत। भवतु अग्रे पाठः प्रारभ्यते। काश्री धातुः वर्तते, अयं रिदित् अस्ति। तस्य फलं भवति नागलोपि शाश्वृदिताम् इत्यनेन चङ्परेणौ उपधाह्रस्वस्य निषेधः। अयं धातुः शब्दकुत्सायाम् अर्थे वर्तते। शब्दगताया कुत्सा निंदा, निंदिते शब्दे गर्हिते शब्दे अयं धातुः प्रयुज्यते। शृण्वन्ति भवन्तः श्वासकासः रोगो भवति। कासः यत्र जनाः कासन्ते, हिंदी भाषायां खांसी इत्युच्यते। अस्यैव शब्दस्य अपभ्रंशः प्रयोगः। कास धातोः कासः तस्यैव हिंदी भाषायां भवति खांसी इति। अस्य धातोः रूपाणि लटि कासते, लिटि चकासे, लुटि कासिता, लृटि कासिष्यते, लोटि कासताम्, लङि अकासत, विधिलिङि कासेत, आशीर्लिङि काशिशिष्ट, लुङि अकाशिष्ट, लृङि अकाशिष्यत। अत्र लिटि रूपम् अशुद्धम् उक्तम्। लिटि रूपं भविष्यति काशाञ्चक्रे, यतोहि कास् प्रत्ययादाम मंत्रे लिटि इति सूत्रेण कास धातोः आम् प्रत्ययो भवति। आमः इत्यनेन लिटः लुकि, तथा क्रिञ्चानुप्रयुज्यते लिटि इत्यनेन भूलिट्, क्रिलिट्, अस्लिट् इत्येतेषां त्रयाणाम् अनुप्रयोगे क्रिलिट् इत्यनुप्रयोग पक्षे आत्मनेपदे काशाञ्चक्रे आम प्रत्ययवत् क्रियोनुप्रयोगस्य इत्यनेन यः प्रकृतिभूतः धातुः काश धातुः स आत्मनेपदी, अतः अनुप्रयुज्यमानात् क्रिय धातोरपि आत्मनेपदम् एव भवति, न तो परस्मैपदम्। भूलिट् इत्यनुप्रयोगे कासां बभूव, अस्लिट् इत्यनुप्रयोगे कासामास इत्येतानि रूपाणि भवन्ति इति शोधयित्वा उक्तानि। ग्रन्थेपि उल्लेखो वर्तते काशाञ्चक्रे। स्मारितः ग्रन्थकारेण लिटि आम् प्रत्ययस्य स्मारणं कृतम्। अग्रे अस्ति
भास्री दीप्तौ दीप्त्यर्थकः भास धातुः अयमपि बहु प्रयोग विषयः। अस्य धातोः प्रयोगाः यत्र तत्र बाहुल्येन लभ्यन्ते। तस्य भाषा सर्वमिदं विभाति। भाषा इत्यत्र भास इति प्रातिपदिकम् अस्मादेव धातोः संपन्नं क्विबन्ततया तृतीयैकवचने रूपं वर्तते भाषा। संपूर्णः मंत्रः स्मरणीयः। न तत्र सूर्यो भाति न चंद्र तारकम नेमा विद्युतो भान्ति कुतोऽयम् अग्निः तमेव भान्तमनुभाति सर्वं तस्य भाषा सर्वमिदं विभाति। विभाति इत्यत्र तु भा धातुः वर्तते, अदादिगणौ आगच्छति। अत्र यः धातुः भाष धातुः तस्य प्रयोगः वर्तते तृतीयैकवचने भाषा। भाष धातुः क्विपि क्विबन्तं भास इति प्रातिपदिकं भवति। तस्य तृतीयैकवचने रूपं वर्तते भाषा। न तद् भासयते सूर्यो न शशांको न पावकः तो भासयते इति भास धातोः अस्मात् प्रेरणायां णिचि भासि इति ण्यन्तात् धातोः रूपं वर्तते भासयते इति। अस्य धातोः लटि रूपं भासते, लिटि बभासे, लुटि भासिता, लिटि भासिष्यते, लोटि भासताम, लङि अभासत, विधिलिङि भासेत, आशीर्लिङि भाष्यशिष्ट, लुङि अभाशिष्ट, लिङि अभाशिष्यत। अग्रे धातुस्तः णाश्री राश्री शब्दे शब्दार्थकौ द्वौ धातु। प्रथमः अणोपदेशः अणोनः इति णकारस्य नकारे नास धातुः भवति। तस्य रूपाणि लटि नासते, लिटि ननासे, लुटि नासिता, लिटि नासिष्यते, लोटि नाशताम, लङि अनासत, विधिलिङि नासेत, आशीर्लिङि नासिशिष्ट, लुङि अनाशिष्ट, लिङि अनाशिष्यत। रास धातोः लटि रासते, लिटि ररासे, लुटि रासिता, लिटि राशिष्यते, लोटि रासताम, लङि अरासत, विधिलिङि रासेत, आशीर्लिङि राशिशिष्ट, लुङि अराशिष्ट, लिङि अराशिष्यत। ग्रंथे नासते इति नास धातोः लटि रूपम् उक्तम्। अग्रे अस्ति प्रणासते अणोपदेश फलं दर्शितम्। धातोः अणोपदेशतया प्र इति उपसर्गस्थात् निमित्तात् परस्य नकारस्य उपसर्गाद समासेपि अणोपदेशस्य इति णत्वं भवति। उपसर्गस्थात् निमित्तात् परस्य अणोपदेशस्य धातोर्नस्य णकारादेशो भवति। अग्रे धातुरस्ति अणस कौटिल्ये कुटिल व्यवहारे अयं धातुः। अयमपि णोपदेशः। णकारस्य नत्वे नस धातु रूपं भवति। तस्य रूपाणि लटि नसते, लिटि एत्वाभ्यास लोपाभ्यां नेसे। ये तो अयं धातुः अकारवान् अस्ति, ह्रस्वः अकारः अस्ति। तस्य अत एक हल मध्ये नादेशादेर लिटि इति सूत्रेण अकारस्य एकारादेशो भवति, अभ्यासस्य च लोपो भवति। थलि च सेति इत्यनेन थलि अपि भवति। आदेशः यः अस्ति अणकारस्य स्थाने नकारः स लिण् निमित्तको नास्ति। तत्र लिट् लकारः निमित्तं न भवति, स तु अनैमित्तिकः। उपदेशे णकारादेः धातोः
नकारस्य स्थाने नकारः आदेशो भवति। अतएव अत्र एत्वाभ्यास लोपे काचिद् बाधा नास्ति। एत्वाभ्यास लोपाभ्याम रूपम भवति नेसे नेसाते नेसिरे नेसिषे नेशाथे नेसिद्वे नेसे नेसिवहे नेसिमहे अयम आत्मनेपदी अस्ति। अतः अत्र थल नास्ति। यह परस्मैपदी भवति। तत्र मध्यम पुरुषैक वचने सिपः आदेशो थल भवति। तत्र थली च सेटि इति सूत्रं प्रवर्तते। लिटि रूपाणि उक्तानि लोटि नसिता लिटि नशिष्यते लोटि नसतां लङि अनसत विधिलिंगि नसेत आशीर्लिंगि नसिशिष्ट लुङि अनशिष्ट लिंगि अनशिष्यत। अग्रे भ्यस भये इति धातुरस्ति। भये अर्थे भ्यस इति सकारान्तो धातुः। तस्य रूपाणि लटि भ्यसते लिटि बभ्यसे लुटि भ्यसिता लिटि भ्यसिष्यते लोटि भ्यसतां लङि अभ्यसत विधिलिंगि भ्यसेत आशीर्लिंगि भ्यसिशिष्ट लुङि अभ्यसिष्ट लिंगि अभ्यसिष्यत। ग्रंथे रूपमुक्तम् अस्ति भ्यसते इति लटि बभ्यसे इति लिटि। अग्रे धातुरस्ति आङ् शशि इच्छायाम्। आङ् पूर्वकः शशि इति इदित् धातुः इदित्वात् नुमि शंश इति भवति। अयम् आङ् पूर्वकः प्रयुज्यते इच्छायाम् अर्थे। आङ् इति उपसर्ग पूर्वकः शंश धातुः इच्छायाम् अर्थे भवति। अतः अस्य धातोः रूपाणि सर्वेषु लकारेषु आङ् पूर्वकाणि वक्तव्यानि। यथा लटि आशंसते लिटि आशंसे लुटि आशंसिता लिटि आशंसिष्यते लोटि आशंसतां लङि आशंसत विधिलिंगि आशंसेत आशीर्लिंगि आशंसिशिष्ट लुङि आशंसिष्ट लिंगि आशंसिष्यत। लुङि किं रूपम् उक्तम्? आशंसिष्ट इति भवति। लुङि आशंसिष्ट लिंगि आशंसिष्यत। आशंसते लटि रूपम् अस्ति आशंसे लिटि रूपम् उक्तम् अस्ति। अग्रे ग्रसु ग्लसु अदने अदने भक्षणे अदभक्षणे अदादिगणस्य प्रथमो धातुः। भक्षणे अर्थे एतौ द्वौ धातु वर्तेते। उदितौ स्तः उदित्वस्य फलम् इति विकल्पः। ग्रसु ग्रस धातुः ग्लसु ग्लस धातुः। रूपाणि लटि ग्रसते ग्लसते द्वयोः धात्वोः सहैव रूपम् उच्यते। लटि ग्रसते ग्लसते लिटि जग्रसे जग्लसे लुटि ग्रसिता ग्लसिता लिटि ग्रसिष्यते ग्लसिष्यते लोटि ग्रसतां ग्लसतां लङि अग्रसत अग्लसत विधिलिंगि ग्रसेत ग्लसेत आशीर्लिंगि ग्रसिशिष्ट ग्लसिशिष्ट लुङि अग्रसिष्ट अग्लसिष्ट लिंगि अग्रसिष्यत अग्लसिष्यत। जग्रसे जग्लसे इति लिटः रूपे उक्ते। अग्रे धातुरस्ति ईह चेष्टायाम्। चेष्टायाम् अर्थे अयम् ईह धातुः अस्ति। अस्य रूपाणि लटि ईहते ईहते इच्छति अयमपि अर्थो भवति। लिटि ईहाञ्चक्रे
इजादेश्च गुरुमतो नृच्छा इति इजादि गुरुमत्वात् आम प्रत्ययो भवति। क्रिलिट इत्यनुप्रयोगे इहांचक्रे इति रूपम। भूलिट इत्यनुप्रयोगे इहा मास। अस्लिट इत्यनुप्रयोगे भूलिट इत्यनुप्रयोगे इहां बभूव। अस्लिट इत्यनुप्रयोगे इहा मास। लुटी ईहिता। लिटी ईहिष्यते। लोटी ईहताम। लंगी ऐहता। आडागमे आटश्चैति वृद्धौ। विधिलिंगी ईहेत। आशीर्लिंगी ईहिशिष्ट। लुंगी ऐहिष्ट। लिंगी ऐहिष्यत। ततः अग्रे बहि महि वृद्धौ वृद्ध्यर्थकौ द्वौ धातुस्तः द्वावपि इदितौ इदित्वात् नुमि बन्ह मन्ह इति धातु भवतः नकारस्य अनुस्वारे बंह मंह तयोः रूपाणि लटि बंहते मंहते लिटि बबंहे ममंहे लुटि बंहिता मंहिता लिटि बंहिष्यते मंहिष्यते लोटि बंहताम मंहताम लंगी अबंहत अमंहत विधिलिंगी बंहेत मंहेत आशीर्लिंगी बंहिशिष्ट मंहिशिष्ट लुंगी अबंहिष्ट अमंहिष्ट लिंगी अबंहिष्यत अमंहिष्यत। बंहते बबंहे मंहते ममंहे इति रूपाणि उक्तानि। एवमेव अहि धातुः वर्तते गतौ। अयमपि इदित् नुमि नकारस्य अनुस्वारे रूपं भवति अंह तस्य रूपाणि लटि अंहते लिटि आनंगे तस्मात् नुट् द्विहलः इति नुडागमो भवति। लुटि अंहिता लिटि अंहिष्यते लोटि अंहताम लंगी अंहत विधिलिंगी अंहेत आशीर्लिंगी अंहिशिष्ट लुंगी आंहिष्ट लिंगी आंहिष्यत। भवतु अत्र पाठ विरामः। ओम शांति शांति शांति।